ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ श्रीं ह्रीं सरस्वत्यै नमः। ॐ श्रीं ह्रीं सरस्वत्यै नमः। ॐ श्रीं ह्रीं सरस्वत्यै नमः। हरिः ओम् तत्सत् श्रीगुरुभ्यो नमः। हरि ओम् एव्रिवन् and welcome to another session of Gita Yoga. ಇವತ್ತು 2ನೇ ಅಧ್ಯಾಯದ 61, 62, 63ನೇ ಕಲಿಯೋಣ ಬನ್ನಿ. ಹರಿ ಓಂ. तानि ತಾನಿ सर्वाणि ಸರ್ವಾಣಿ संयम्य ಸಂಯಮ್ಯ युक्त ಯುಕ್ತ आसीत ಆಸೀತ मत् ಮತ್ परः ಪರಃ वशे ವಶೇ हि ಹಿ यस्य ಯಸ್ಯ इन्द्रियाणि ಇಂದ್ರಿಯಾಣಿ तस्य ತಸ್ಯ प्रज्ञा ಪ್ರಜ್ಞಾ प्रतिष्ठिता। ಪ್ರತಿಷ್ಠಿತಾ. तानि सर्वाणि संयम्य ತಾನಿ ಸರ್ವಾಣಿ ಸಂಯಮ್ಯ युक्त आसीत मत्परः ಯುಕ್ತ ಆಸೀತ ಮತ್ಪರಃ वशे हि यस्येन्द्रियाणि ವಶೇ ಹಿ ಯಸ್ಯೇಂದ್ರಿಯಾಣಿ तस्य प्रज्ञा प्रतिष्ठिता। ತಸ್ಯ ಪ್ರಜ್ಞಾ ಪ್ರತಿಷ್ಠಿತಾ. तानि सर्वाणि संयम्य युक्त आसीत मत्परः ತಾನಿ ಸರ್ವಾಣಿ ಸಂಯಮ್ಯ ಯುಕ್ತ ಆಸೀತ ಮತ್ಪರಃ वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ವಶೇ ಹಿ ಯಸ್ಯೇಂದ್ರಿಯಾಣಿ ತಸ್ಯ ಪ್ರಜ್ಞಾ ಪ್ರತಿಷ್ಠಿತಾ. तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ತಾನಿ ಸರ್ವಾಣಿ ಸಂಯಮ್ಯ ಯುಕ್ತ ಆಸೀತ ಮತ್ಪರಃ ವಶೇ ಹಿ ಯಸ್ಯೇಂದ್ರಿಯಾಣಿ ತಸ್ಯ ಪ್ರಜ್ಞಾ ಪ್ರತಿಷ್ಠಿತಾ. They are established in perfect knowledge, who subdue their senses and keep their minds ever absorbed in me. ಯಾರು ತಮ್ಮ ಇಂದ್ರಿಯಗಳನ್ನು ನಿಗ್ರಹಿಸಿ ತಮ್ಮ ಮನಸ್ಸನ್ನು ಯಾವಾಗಲೂ ನನ್ನಲ್ಲಿ ಇಡುತ್ತಾರೋ ಅವರು ಪರಿಪೂರ್ಣ ಜ್ಞಾನದಲ್ಲಿ ನೆಲೆಗೊಂಡಿದ್ದಾರೆ. ध्यायतः ಧ್ಯಾಯತಃ विषयान् ವಿಷಯಾನ್
पुंसः पुंसः सङ्गः सङ्गः तेषु तेषु उपजायते उपजायते सङ्गात् सङ्गात् सञ्जायते सञ्जायते कामः कामः कामात् कामात् क्रोधः क्रोधः अभिजायते अभिजायते ध्यायतो विषयान् पुंसः ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते कामात् क्रोधोऽभिजायते ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते ध्यायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते While contemplating on the objects of the senses, one develops attachment to them. Attachment leads to desire, and from desire arises anger. ಇಂದ್ರಿಯ ವಿಷಯಗಳನ್ನು ಚಿಂತಿಸುತ್ತಿರುವವನಿಗೆ ಅವುಗಳಲ್ಲಿ ಆಸಕ್ತಿಯು ಹುಟ್ಟುತ್ತದೆ. ಆಸಕ್ತಿಯಿಂದ ಕಾಮವು ಹುಟ್ಟುತ್ತದೆ. ಕಾಮದಿಂದ ಕ್ರೋಧವು ಹುಟ್ಟುತ್ತದೆ. क्रोधात् क्रोधात् भवति भवति सम्मोहः सम्मोहः सम्मोहात् सम्मोहात् स्मृति स्मृति विभ्रमः विभ्रमः स्मृति स्मृति भ्रंशात् भ्रंशात् बुद्धि बुद्धि नाशः नाशः बुद्धि बुद्धि नाशात् नाशात् प्रणश्यति प्रणश्यति क्रोधात् भवति सम्मोहः क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो स्मृतिभ्रंशाद् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति बुद्धिनाशात् प्रणश्यति क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो
बुद्धिनाशात् प्रणश्यति स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति क्रोधाद्भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति Anger leads to clouding of judgment, which results in bewilderment of memory. When memory is bewildered, the intellect gets destroyed. And when the intellect is destroyed, one is ruined. ಕ್ರೋಧದಿಂದ ಸಮ್ಮೋಹವು ಉಂಟಾಗುತ್ತದೆ ಸಮ್ಮೋಹದಿಂದ ಸ್ಮೃತಿಯ ಭ್ರಮೆಯುಂಟಾಗುತ್ತದೆ ಸ್ಮೃತಿಯ ಭ್ರಮೆಯಿಂದ ಬುದ್ಧಿ ನಾಶವಾಗುತ್ತದೆ ಬುದ್ಧಿನಾಶದಿಂದ ಅವನು ನಾಶವಾಗುತ್ತಾನೆ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय ॐ शान्ति शान्ति शान्तिः मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरिः ओम तत्सत् श्रीगुरुभ्यो नमः सर्वं श्रीकृष्णार्पणमस्तु हरि ओम एवरीवन थैंक यू फॉर जॉइनिंग टुडे हरि ओम थैंक यू धन्यवाद